నారాయణీయం దశకం 28 గరళం తరళానలం పురస్తాద్ జలరుద్విజగాలకాలకూటం అమరస్తుతివాదమోదనిఘ్నో గిరిశస్తన్నిపపో భవత్ప్రియార్థం నమస్తే అస్తు భగవన్ విశ్వేశ్వరాయ మహాదేవాయ త్రయంబకాయ త్రిపురాంతకాయ त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। विमतत्सुसुरासुरेषु जातासुरभिस्तां ऋषिशून्यदाश्रितामन् हयरत्नमबूदते भरत्नं द्योतरुच्चाक्षरसः सुरेषु तानि जगदीश भवत्परा तदानीं कमनीया कमला बभूव देवी अमलामवलोक्ययां विलोलः सकलोऽपि सृहयां बभूव लोकः त्वयि दत्तहृदे तदैव देव्ये त्रिदशेन्द्रो मणिपीठिकां यतारीं सकलोपहृताभिशेषनीयैः ऋषयस्तां श्रुतिगिर्भिरव्यपिञ्चन् अभिषेकजलानुपातिमुग्ध त्वदपाङ्गैरवभूषिताङ्गवल्लीं मणिकुण्डलपीतचेलहार प्रमुखैस्तामरादयोन्वभूषन् वर्णस्रजमाप्तभृङ्गनादां ददती स कुचकुम्भमन्दयाना पदसिञ्जितमञ्जुनूपुरा त्वां कलितव्रीलविलासमाससादा गिरिशद्रुहिणादि सर्वदेवान् गुणभाजोऽप्यविमुक्तदोषलेशान् अवमृश्य सदैव सर्वरम्ये निहिता त्वय्यनयापि दिव्यमाला पुरसा तरसा ममानिथैनां भुवनानां जननीमनन्यभावां त्वदुरो विलसत्तदीक्षणश्री परिवृष्ट्या परिपुष्टमास विश्वम् अतिमोहनविभ्रमा तदानीं मदयन्ती खलु वारुणी निरागात् तमसः पदवीपदास्त्वमेन मतिसम्माननया महासुरेभ्यः तरुणाम्बुदसुन्दरस्तथा त्वं ननु धन्वन्तरिरुत्थितोऽम्बुरासे अमृतं कलसे वहन् कराभ्याम् अखिलार्तिं हर मारुतालये सा। ఈ నారాయణ అఖిల గురువు ఇక్కడ చెప్పకూడదండి.